ॐ हर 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 नमः सोमाय च रुद्राय च नमस्ताम्राय चारणाय च नमः सिंहाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यः नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्याय च कूल्याय च पार्याय च वार्याय च प्रतरणाय चोतरणाय च नमाधार्याय च लाद्याय च नमः श्वेष्याय च फेन्याय च शिखत्याय च प्रवाह्याय च नमरण्याय च प्रपद्याय च किगंशिलाय च क्षयनाय च नमः कपर्दिने च पुलन्तये च नमः गोष्ठ्याय च गुरुव्याय च नमः स्थल्प्याय च गेह्याय च काट्याय च गौहरेष्ठाय च नमो हृदयाय च निवेश्याय च पाकंसव्याय च रजिष्याय च नमः शुष्काय च हरित्याय च नमो लोप्याय चोलोप्याय च ऊर्म्याय च शूर्म्याय च परण्याय च पर्णसिद्ध्याय च नमो पकुर्माणाय चावबिन्दते च नमो अक्विदते च प्रक्विदते च नमो वहागिरिकेभ्यो देवानागं नमः हर हर महादेव शंभो शंकर ओं नमः शिवाय गुंटूर नगरे पेरेचल्ल नलपाड समीपे अतिवृष्टनावृष्टिराजभय चोरभय अग्निभय देशारिष्टाभिषां चर्दं भोगं पादिसरोपर्दव निवारणार्थं श्री कैलासगिरिनाथेश्वर स्वामी देवतां पूजां करिष्यामि शाकिनी डाकिनी कामिनी मोहिनी मारी गण ब्रह्म राक्षस बेतालादि सकल पैशाचिक निवृत्त्यर्थं श्री कैलासनाथेश्वर स्वामी देवतामुद्दिश्य देवता प्रीत्यर्थम् ॐ सर्वे जनाः सुखिनो भवन्तु सर्वे भक्तानां सुखिनो भवन्तु सर्वे लोकानां सुखिनो भवन्तु ॐ शान्ति शान्ति शान्ति।